ஸ்ரீ குருபியோனமக அனைவருக்கும் நமஸ்காரம் இன்று தேய்பிரை பஞ்சமி திதி அன்னை வாராகி கூறிய தேய்பிரை பஞ்சமி திதியில் அன்னையை வழிபட எப்பேற்பட்ட நோய் கடன் எதிரிகள் வம்பு வழக்கு பிரச்சனைகள் எல்லாமே விலக்கிடும் அன்னையின் ஸ்ரீ கிராத்த வாராகி ஸ்தோத்திரம் மிகவும் சக்தி வாய்ந்தது இந்த நாளில் வாராகி அன்னையை வணங்கி இந்த கிராத்த வாராகி ஸ்தோத்திரத்தை சொல்வதால் எதிரிகள் தொல்லை நீங்கும் விரோதிகளும் நண்பர்களாவார்கள் எதிர்பாராத ஆபத்துகளும் விபத்துகளும் விலகி ஓடும் தைரியம் தன்னம்பிக்கை அதிகரிக்கும் நீண்ட நாள் நோய்கள் குணமாகும் செய்வினை கோளாறுகள் நீங்கும் அன்னையின் அருள் பரிபூரணமாக கிடைக்கும் அப்படின்னு இந்த ஸ்தோத்திரத்துல சொல்லப்பட்டிருக்கு நம்ம ஸ்தோத்திரத்தை பார்க்கலாம் श्री किरातवाराखिस्तोत्रमहामन्त्रस्य दूर्वासो भगवान् ऋषिः अनुष्टुप् चन्दः श्री किरातवाराहीमुद्रारूपिणि किरात देवता होम्बीजं रं शक्तिः ीं कीलकं मम सर्वशत्रुक्षयार्थं श्री किरातवाराखिस्तोत्रजपे विनियोगः उग्ररूपां महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराखीं वन्दे कं कार्यसिद्धये स्वापकीनां मदालस्याम् अप्रमत्तामतामसीं दंशाकराळवदनां विकृतास्यां मकारवां ऊर्ध्वकेशीमुग्रधरा सोमसूर्याग्निलोचनां लोचनाग्निस्फुलिङ्गाद्यैद्भस्मीकृत्वा जगत्त्रयं जगत्त्रयं मोदयन्ते मट्टहासैर्मुहुर्मुकुः खड्गं च मुसलं चैव पाशं शोणितपात्रकम् ददतीं पञ्च शाकैस्वैस्वर्णाभरणभूषिताम् गुञ्जामालां शङ्खमालां नाणारत्नविभूषितां वैरिपत्नीकण्ठसूत्रच्छेदनक्षुररूपिणीम् क्रोधोदतां प्रजाहन्तृक्षुरिकेवस्थितां सदा जितरम्भोरुयुगलां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्तामीश्वरीं परदेवतां विभज्य कण्ठदंश्राभ्यां पिबन्तीमसृजं रिपोः गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः कपोतायाश्च वाराही पतत्यशनया रिपौ सर्वशत्रुञ्च शुष्यन्ति कम्पन्ति सर्वव्यादयक विधिविष्णुशिवेन्द्राद्या मृत्युभीतिपरायणाः एवं जगत्त्रयक्षोभकारक्रोधसंयुतां साधकानां पुरस्तित्वा प्रवदन्तीं मुकुर्मुकुकु प्रचरन्तीं भक्षयामि तपःसाधकतेरिपून् तेऽपि ्याणो ब्रह्मजिह्वा शत्रुमारणतत्परां त्वगशृङ्गमां समेदोऽस्ति मज्जा शुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रो रचिरात्प्राणहारिणी महादेवीं याचेकं शत्रुपीडनं शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमी सर्वशत्रुविनाशार्थं त्वामखं शरणं गतक तस्मादवश्यं शत्रूणां वाराहि कुरुनाशनम् पातुमिच्छामि वाराही देवि त्वं रिपुकर्मतक मारयाशु महादेवी तत्कथां तेन कर्मणा आपदशत्रुभूताया ग्रहोत्ताराजकाश्च नानाविदाशवाराहि स्तम्भयाशु निरन्तरं शत्रुग्रामगृकान् देशान्त्राष्ट्राण्यपि च सर्वदा उच्चाटयाशु वाराही भृगवत्प्रमताशु तान् मुकामुकसंज्ञाश्च शत्रूणां च परस्परं विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं। यथा नश्यन्ति रिपवस्तथा विद्वेषणं कुरु यस्मिन् काले रिपुस्तम्बं भक्षणाय समर्पितम् इदानीमेव वाराहि भुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जनान् नित्यं विद्वेष हसन्ति च दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय हन्तु ते मुसलशत्रून् अशनिः पतनादिव शत्रुदेहान् हलं तीक्ष्णं करोतु शकलीकृतान् हन्तु गात्राणि शत्रूणां दंश्रावाराहिते शुभे पादनकैर्हत्वा शत्रून् सुदुस्सखान् पादे निपीड्य शत्रूणां गात्राणि महिशोयता तां स्ताडयन्ती शृङ्गाभ्यां रिपुं नाशय मेधुना किमुक्तैर्बकुभिर्वाक्यचिरा शत्रुनाशनं कुरु वश्यं कुरु कुरु वाराही भक्तवत्सले एतत् किरात वाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदम् त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्रुते मुसलेनाथशत्रुं मारयन्ति स्मरन्ति ये क्ष्यारूढां सुवर्णाभां जपेत् तेषां न संशयः अचिरा दुस्तरं साध्यं हस्तेनाकृष्य दीयते एवं ध्याये जपे देवीम् आकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्याये जपे देवीं, देवीं जनवश्यमाप्नुयात् दंश्चादृतभुजां नित्यं प्राणवायुं प्रयच्छति दूर्वास्यां संस्मरे देवीं भूलाभं याति बुद्धिमान् सकलेष्टात्तदा देवी साधकस्तत्र दुर्लभः इति श्री सम्पूर्णं श्रीगुरुभ्यो नमः பாராகி அன்னையின் சக்தி வாய்ந்த இந்த ஸ்தோத்திரத்தை சொல்வதால் சத்ரு பயம் நீங்கும் எப்பேற்பட்ட ஆபத்துகளும் விலகிடும் அன்னையை வணங்கி இந்த பஞ்சமியில் பாராயணம் செய்து பலன் பெற்றிடுவோம் நல்லதே நடக்கும் நமஸ்காரம்